ஸ்ரீமத் பாகவதம் 6வது ஸ்கந்தம் 17வது அத்தியாயம். அத சப்ததசோऽध्यायः. ஸ்ரீசுக உவாச்ச யதः சாந்தர்ஹிதோऽனந்தस्तस्यै कृत्वा दिशे नमः विद्याधरश्चित्रकेतुश्चचार गगने चरः सलक्ष्यं वर्षलक्षाणाम् अव्याहत बलेन्द्रियः स्तूयमानो महायोगी मुनिभिः सिद्धचारणैः कुलाचलेन्द्रो नीषु नानासङ्कल्पसिद्धिषु रेमे विद्याधरश्रीभिर्गापयन् हरिमीश्वरम् एकदा स विमानेन विष्णुदत्तेन भास्वता गिरीशं ददृशे गच्छन् परितं सिद्धचारणैः आलिङ्ग्याङ्कीकृतां देवीं बाहुना मुनिसंसदि उवाच देव्या शृण्वत्या जहार्षोच्चैस्तदन्तिके। चित्रकेतुरुवाच एष लोकगुरुसाक्षात् धर्मं वक्ता शरीरिणाम् आस्ते मुख्यसभायां वै मिथुनीभूय भार्यया जडाधरस्तीव्रतापा ब्रह्मवादी सभापतिः अङ्गीकृत्य स्त्रियं चास्ते गतह्रीप्राकृतो यथा प्रायशः प्राकृताशापि स्त्रियं रहसि बिभ्रति अयं महाव्रतधरो बिभर्ति सदसि स्त्रियम्। श्रीशुक उवाच भगवानपि तच्छ्रुत्वा बृहस्याघादधिर्नृप तूष्णीं बभूव सदसि सभ्याश्च तदनुव्रताः इत्येतद्वीर्यविदुषी ब्रुवाणे बह्वशोभनं रुषाः देवी दृष्टाय निर्जितात्माभिमानिने। पार्वत्युवाच अयं किधुना लोके शास्ता दण्डधरप्रभुः अस्मद्विधानां दुष्टानां निर्लज्जानां च विप्रकृते न वेदधर्मं किल पद्मयोनिः न ब्रह्मपुत्रा भृगुनारदाद्याः न वै कुमारः कपिलो मनुष्य येनो निषेधन्त्यतिवर्तिनं हरम् येषामनुध्येयपदाब्जयुग्मं जगद्गुरुं मङ्गलमङ्गलं स्वयं यक्षत्रबन्धुपरिभूय सूरीन् प्रशास्ति दृष्टस्तदयं हि धन्दयः नायमर्हति वैकुण्ठपादमूलोपसर्पणं सम्भावितमतिस्तब्ध साधुभिः पर्युपाशितम् अथ पापीयसीं योनिम् आसूरीं याहि दुर्मते यतेह भूयो महतां न कर्ता पुत्र किल्बिषम्। श्रीशुक उवाच एवं शप्तश्चित्रकेतुर्विमानादवरुह्य सः प्रसादयामास सती मूर्ध्नानम्रेण भारत। चित्रकेतुरुवाच प्रतिगृह्णामि ते शापम् आत्मनो अञ्जलिनाम्बिके देवैर्मर्त्याय यत्प्रोक्तं पूर्वदिष्टं हि तस्य तत् संसारचक्रे तस्मिन् जन्तुरज्ञानमोहितः भ्राम्यन् सुखं च दुःखं च भुङ्क्ते सर्वत्र सर्वदा नैवात्मान परश्चापि कर्ता स्यात् सुखदुःखयोः कर्तारं मन्यते प्राज्ञ आत्मानं परमेव च गुणप्रवाह एतस्मिन् ख शापकोऽन्वनुग्रहः क स्वर्गो नरकः को वा किं सुखं दुःखमेव वा एकसृजति भूतानि भगवानात्ममायया येषां बन्धं च मोक्षं च सुखं दुःखं च निष्कलः
न तस्य कच्चिद्धैतप्रतीपो न ज्ञाति बन्धुर्न परो न च स्वः समस्य सर्वत्र निरञ्जनस्य सुखेन रागः कुत एव रोषः तथापि तच्छक्तिविसर्गयेषां सुखाय दुःखाय हिताहिताय बन्धाय मोक्षाय च मृत्युजन्मनोः शरीरिणां संसृतये अवकल्पते अतः प्रसादयेन त्वां शापमोक्षाय भामिनी यन्मन्यसे असाधुक्तं मम तत्क्षम्यतां सती। श्रीशुक उवाच इति प्रसाद्य गिरिशौ चित्रकेतुररिन्दम जगाम स्वविमानेन पश्यतोस्मयतोस्तयोः ततस्तु भगवान् रुद्रो रुद्राणीम् इदम् अब्रवीत् देवर्षिदैत्यसिद्धानां पार्षदानां च शृण्वताम्। श्रीरुद्र उवाच दृष्टवत्यशिशुश्रोणि हरेरद्भुतकर्मणः माहात्म्यं भृत्यानां निःस्पृहाणां महात्मनां नारायणपरा सर्वेण कुतश्चन बिभ्यति स्वर्गाभवर्गनरकेष्वपि तुल्यार्थददर्शिनः देहीनां देहसंयोगाद्वन्द्वानीश्वरलीलया सुखं दुःखं मृतिर्जन्म शापो अनुग्रह एव च अविवेककृतपुंसो ह्यर्थभेद इवात्मनि गुणदोषविकल्पश्च विदेव स्वजीवत्कृतः वासुदेव भगवती भक्तिमुद्वहतां नृणां ज्ञानवैराग्यवीर्याणां नेह कश्चित् व्यपाश्रयः नाहं विरिञ्चो न कुमारनारदो न ब्रह्मपुत्रा मुनयः सुरेशाः विधामयस्य हितमं शकांशका न तत्स्वरूपं पृथगीशमानिनः न ह्यस्यास्ति प्रिय कश्चिन्नाप्रियस्वपरोऽपि वा आत्मत्वात् सर्वभूतानां सर्वभूतप्रियो हरिः तस्य चायं महाभागश्चित्रकेतुप्रियोऽनुगः सर्वत्र समदृक्शान्तो ह्यहंश्चैवाच्युतप्रियः तस्मान् विस्मयकार्यपुरुषेषु महात्मसु महापुरुषभक्तेषु शान्तेषु समदर्शिषु। श्रीशुक उवाच इति श्रुत्वा भगवता शिवस्योमाभिभाषितं बभूव शान्तधिराजन् देवी विगतविस्मया इति भागवतो देव्या प्रतिशप्तुमलन्तमः मूर्ध्ना संजगृहे शापं एतावत् साधुलक्षणम् जज्ञे त्वष्टुर्दक्षिणाग्नौ दानवीं योनिमाश्रितः वृत्र इत्यभिविख्यातो ज्ञानविज्ञानसंयुतः एतत्ते सर्वमाख्यातं यन्मां त्वं परिपृच्छसि वृत्रस्य असुरजातेश्च कारणं भगवन्मतेः इतिहासमिमं पुण्यं चित्रकेतोर्महात्मनः माहात्म्यं विष्णुभक्तानां श्रुत्वा बन्धात् विमुच्यते य एतत्प्रातरुद्धाय श्रद्धाय वाक्यतः पठेत् इतिहासं हरिं स्मृत्वा स याति परमां गतिम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे चित्रकेतुशापो नाम सप्तदशोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।